ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो मृत्वा अत्यतिष्ठदिशाङ्गुलं पुरुषये वेदकं सर्वं यद्भूतं यच्छपव्यम् उतामृतत्वशेषानः यदन्नेनादिरोहति एतावानस्य महिमा अतो पूर्षः पादोऽस्य विश्वाभूतानि त्रिपादस्य मृदन्दिवी त्रिपादूर्भ उदयत्पुरुषः पादोऽ सेहाभवात् पुनः ततो विश्वन्यक्रामत् शासनानशने अपि तस्माद्विराडजायत विराजो विराजोऽधिपुरुषः सजातोऽत्यरिच्छतः पश्चाद्भूमिमतो पुरः यत्पुरुषेण अविशा देवायज्ञमतन्वता वसन्तो अस्यासीराज्यं ग्रीष्महिद्मशरद्धवि सप्तास्यासन्परिधः त्रिसप्त समिदकृता देवायद्यज्ञं तनुवाना अबध्नन् पुरुषं पशुं तं यज्ञं वरीषि प्रोक्षन् पुरुषं जातमग्